ॐ श्रीगणेशाय नमः। अथ श्रीसङ्कटनाशन गणेशस्तोत्र। प्रणम्य शिरसा देवं गौरीपुत्रं विनायक। भक्तावासं स्मरे नित्यं मायुष्कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयक। तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थक। लम्बोदरं पञ्चमं च षष्ठं विकटमेव च। सप्तमं विघ्नराजेन्द्र धूम्रवर्णं तथाष्टमम्। नवमं भालचन्द्रं च दशमं तु विनायक। एकादशं गणपते द्वादशं तु गजानन। द्वादशैतानि नामानि त्रिसन्ध्यम्य पठेन्नरः। न च विघ्नभयं तस्य सर्वसिद्धिकरं परा। विद्यार्थी लभते विद्या धनार्थी लभते धना। पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गते। जपे गणपतिस्तोत्रम् षड्भिर्मासै फलं लभेत्। संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वाय समर्पयेत्। तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। प्रणम्य शिरसा देवं गौरीपुत्रं विनायक। भक्तावासं स्मरे नित्यं मायुष्कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयक। तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थक। लम्बोदरं पञ्चमं च षष्ठं विकटमेव च। सप्तमं विघ्नराजेन्द्र धूम्रवर्णं तथाष्टमम्। नवमं भालचन्द्रं च दशमं तु विनायक। एकादशं गणपते द्वादशं तु गजानन। द्वादशैतानि नामानि त्रिसन्ध्यम्य पठेन्नरः। न च विघ्नभयं तस्य सर्वसिद्धिकरं परा। विद्यार्थी लभते विद्या धनार्थी लभते धना। पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गते। जपे गणपतिस्तोत्रम् षड्भिर्मासै फलं लभेत्। संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वाय समर्पयेत्। तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। प्रणम्य शिरसा देवं गौरीपुत्रं विनायक। भक्तावासं स्मरे नित्यं मायुष्कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयक। तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थक। लम्बोदरं पञ्चमं च षष्ठं विकटमेव च। सप्तमं विघ्नराजेन्द्र
धूम्रवर्णम् तथाष्टमम् नवमम् भालचन्द्रम् च दशमम् तु विनायकम् एकादशम् गणपते द्वादशम् तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यम् यः पठेन्नरः न च विघ्नभयम् तस्य सर्वसिद्धिकरम् परा विद्यार्थी लभते विद्या धनार्थी लभते धना पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गते जपेत् गणपतिस्तोत्रम् षड्भिर्मासैः फलम् लभेत् संवत्सरेण सिद्धिम् च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणम्य शिरसा देवम् गौरीपुत्रम् विनायकम् भक्तावासम् स्मे नित्यम् मायुष्कामार्थसिद्धये प्रथमम् वक्रतुण्डम् च एकदन्तम् द्वितीयकम् तृतीयम् कृष्णपिङ्गाक्षम् गजवक्त्रम् चतुर्थकम् लम्बोदरम् पञ्चमम् च षष्ठम् विकटमेव च सप्तमम् विघ्नराजेन्द्र धूम्रवर्णम् तथाष्टमम् नवमम् भालचन्द्रम् च दशमम् तु विनायकम् एकादशम् गणपते द्वादशम् तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यम् यः पठेन्नरः न च विघ्नभयम् तस्य सर्वसिद्धिकरम् परा विद्यार्थी लभते विद्या धनार्थी लभते धना पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गते जपेत् गणपतिस्तोत्रम् षड्भिर्मासैः फलम् लभेत् संवत्सरेण सिद्धिम् च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणम्य शिरसा देवम् गौरीपुत्रम् विनायकम् भक्तावासम् स्मे नित्यम् मायुष्कामार्थसिद्धये प्रथमम् वक्रतुण्डम् च एकदन्तम् द्वितीयकम् तृतीयम् कृष्णपिङ्गाक्षम् गजवक्त्रम् चतुर्थकम् लम्बोदरम् पञ्चमम् च षष्ठम् विकटमेव च सप्तमम् विघ्नराजेन्द्र धूम्रवर्णम् तथाष्टमम् नवमम् भालचन्द्रम् च दशमम् तु विनायकम् एकादशम् गणपते द्वादशम् तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यम् यः पठेन्नरः न च विघ्नभयम् तस्य सर्वसिद्धिकरम् परा विद्यार्थी लभते विद्या धनार्थी लभते धना पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गते जपेत् गणपतिस्तोत्रम् षड्भिर्मासैः फलम् लभेत् संवत्सरेण सिद्धिम् च
लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वाय समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणम्य शिरसा देवम् गौरीपुत्रम् विनायक भक्तावासं स्मरे नित्यम् मायुष्कामार्थसिद्धये प्रथमम् वक्रतुण्डम् च एकदन्तम् द्वितीयकम् तृतीयम् कृष्णपिङ्गाक्षम् गजवक्त्रम् चतुर्थकम् लम्बोदरम् पञ्चमम् च षष्ठम् विकटमेव च सप्तमम् विघ्नराजेन्द्र धूम्रवर्णम् तथाष्टमम् नवमम् बालचन्द्रम् च दशमम् तु विनायकम् एकादशम् गणपते द्वादशम् तु गजानन द्वादशैतानि नामानि त्रिसन्ध्यम्य पठेन्नरः न च विघ्नभयम् तस्य सर्वसिद्धिकरम् परा विद्यार्थी लभते विद्या धनार्थी लभते धन पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गते जपे गणपतिस्तोत्रम् षड्भिर्मासै फलम् लभेत् संवत्सरेण सिद्धिम् च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वाय समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणम्य शिरसा देवम् गौरीपुत्रम् विनायक भक्तावासं स्मरे नित्यम् मायुष्कामार्थसिद्धये प्रथमम् वक्रतुण्डम् च एकदन्तम् द्वितीयकम् तृतीयम् कृष्णपिङ्गाक्षम् गजवक्त्रम् चतुर्थकम् लम्बोदरम् पञ्चमम् च षष्ठम् विकटमेव च सप्तमम् विघ्नराजेन्द्र धूम्रवर्णम् तथाष्टमम् नवमम् बालचन्द्रम् च दशमम् तु विनायकम् एकादशम् गणपते द्वादशम् तु गजानन द्वादशैतानि नामानि त्रिसन्ध्यम्य पठेन्नरः न च विघ्नभयम् तस्य सर्वसिद्धिकरम् परा विद्यार्थी लभते विद्या धनार्थी लभते धन पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गते जपे गणपतिस्तोत्रम् षड्भिर्मासै फलम् लभेत् संवत्सरेण सिद्धिम् च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वाय समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः।